नमो नमः। सुप्रभातम्। अहम् अस्मि हसमुखः। हसमुख बूच। पूर्वे वयं चर्चाम् अकरोत्। गीता द्वारा संस्कृतं भागः द्वितीयः सप्तमी विभक्ति। अधुना वयं चर्चां कुर्मः गीता द्वारा संस्कृतं भागः तृतीयः सप्तमी विभक्ति। अहं संस्कृतस्य शाश्वतः छात्रः अस्मि। अग्रे सरामः। गीता द्वारा संस्कृतं त्रि गीतायाः सप्तमी विभक्ति। प्रत्येक अध्यायस्य समापने गीतायाः यः श्लोकः अस्ति। प्रत्येक अध्यायस्य समापने वयं चर्चाम् अकरोत्। पूर्वे अहं वदामि ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे यदा प्रथमः अध्यायः भवति अर्जुन विषाद योगो नाम प्रथमोऽध्यायः अर्थात प्रथम अध्यायः समाप्तः। प्रत्येक अध्यायस्य समापने यः श्लोकः भवति। I want to clarify that though I like to call it shloka, a word, I do not know perfectly whether it can be called as a shloka. क्षम्यताम्। यह श्लोकः अपूर्ण भवति इति अहम् अपि न ज्ञातवान् पूर्वे। संपूर्ण श्लोकः अहं नाउ पठामि। ओम तत्सदिति श्रीमहाभारते शतसहस्रयां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यास योगो नामाष्टदशोऽध्यायः यः अष्टोदश अध्यायस्य अन्ते अस्ति। यदा द्वितीय अध्यायः अस्ति श्लोकः अहं वदामि। ओम तत्सदिति श्रीमहाभारते शतसहस्रयां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः। प्रत्येक अध्याय से समापन।
अध्यायस्य नाम भिन्नं भवति। इति कारणेन यः श्लोकः अपि भिन्नः भवति। समापन अंत भागः। संपूर्ण श्लोकः इति प्रकारेण अस्ति। श्री महाभारते महाभारतमा शतशास्त्रयां 100 सहस्र 100,000 એટલે 1,00,000 શ્લોકોમાં વૈયાસિક્યામ in the epic of Vyasadeva એટલે જે વ્યાસ પ્રભુએ લખેલ છે ત્યારે ભીષ્મ પર્વમાં શ્રી મહાભારતે સપ્તમી વિભક્તિ, શત સહસ્રયામ સપ્તમી વિભક્તિ, સંહિતાયામ સપ્તમી વિભક્તિ, વૈયાસિક્યામ સપ્તમી વિભક્તિ, ભીષ્મ પર્વણી સપ્તમી વિભક્તિ. And અગ્રે શ્રીમદ ભગવદ ગીતા સુ સપ્તમી વિભક્તિ, ઉપનિષત્સુ સપ્તમી વિભક્તિ, બ્રહ્મ વિદ્યાયામ સપ્તમી વિભક્તિ, યોગ શાસ્ત્રે સપ્તમી વિભક્તિ, શ્રી કૃષ્ણાર્જુન સંવાદે સપ્તમી વિભક્તિ, મોક્ષ સંન્યાસ યોગો નામાસ્તદશોऽધ્યાયઃ. સપ્તમી વિભક્તિ अनुवादः आंग्लभाषायां locative case dominates here. Everywhere it is Saptami Vibhakti, almost everywhere. This is something unique, and that's why I wanted to discuss with you. And I wanted to share with you. अहम अनुसंशयामि एतत् पुस्तकम संस्कृत भगवद गीता ग्रामर भक्ति वेदांत स्वामी language school. This particular book is available in 3 volumes, and you can access it at archives.org, archives.org or org, where it is freely available. यह महान पुस्तकम अस्ति. अहम धन्यवादः प्रस्तुतं कर्तुम् इच्छामि. परम पूज्य आदरणीय श्री किशोरभाई दवे महोदयः, who founded Sadhana Mandir at Jamnagar, and I was one of the early students of that Sadhana Mandir, Gita Vidyalaya. It was my great privilege to learn Gita at that time, 1955 to 1958, from
આદરણીય શ્રી કિશોરભાઈ દવે મહોદય, who is no more with us. मम धन्यवादः प्रति संस्कृत भारती संस्था रक्षा हस्मुख बुच माई वाइफ मम पत्नी मम कुटुंबस्य सदस्याः परिवार संस्कृतं व्हाट्सएप ग्रुप परिवार संस्कृतं संचालक श्री भरेंदुभाई बुच महोदय, यूनाइटेड स्टेट्स। भवान् सर्वेभ्यः I do want to add that this particular computer was assembled by my son Pratik Buch, and all the softwares were provided by him, which are being used regularly by me. Thank you all. धन्यवादः सर्वेभ्यः. पुनः मिलिष्यामः. नमो नमः.